ॐ सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। ॐ श्रीमाधवायै नमः। इति श्रीमद्भागवत महापुराणं नवमस्कन्धः अथ प्रथमोऽध्यायः। राजोवाच मन्वन्तराणि सर्वाणि त्वयोक्तानि श्रुतानि मे वीर्याण्यनन्तवीर्यस्य हरेस्तत्र कृतानि च योऽसौ सत्यव्रतो नाम राजर्षिर्द्रविडेश्वरः ज्ञानं यो अतीतकल्पान्ते लेभे पुरुषसेवया स वै विवस्वतः पुत्रो मनुरासीदिति श्रुतं त्वत्तस्तस्य सुदाश्चोक्ता इक्ष्वाकुप्रमुखा नृपागां तेषां वंशं पृथक् ब्रह्मन् वंश्यानुचरितानि च कीर्तयस्व महाभागन्नित्यं शुश्रूषतां हिनः ये भूता ये भविष्याश्च भवन्त्यद्यधनाश्च ये तेषां नः पुण्यकीर्तीनां सर्वेषां वद विक्रमान् सुतोवाच एवं परीक्षिता राज्ञा सदसि ब्रह्मवादिनां पृष्टः प्रोवाच भगवान् शुकः परमधर्मवित्। श्रीशुक उवाच श्रूयता मानवो वंशः प्राचुर्येण परन्तप न शक्यते विस्तरतो वक्तुं वर्षशतैरपि परावरेषां भूतानाम् आत्मा यः पुरुषः परः स एवासीधितं विश्वं कल्पान्ते अन्यन्न किञ्चन तस्य नाभे समभवत् पद्मकोशो हिरण्मयः तस्मिन् जज्ञे महाराज स्वयंभुश्चतुराननः मरीचिर्मनसस्तस्य जज्ञे तस्यापि कश्यपः दाक्षायण्यां ततोऽधित्यां विवस्वानभवत्सुतः ततो मनुश्राद्धदेवः संख्यायामास भारत श्रद्धायां जनयामास दशपुत्रान् स आत्मवान् इक्ष्वाकुनृगशर्याति दिष्टदृष्टकरुषकान् नरीष्यन्तं पृषध्रं च नभगं च कविं विभुः अप्रजस्य मनोः पूर्वं वसिष्ठो भगवान् किल मित्रावरुणयोरिष्टिं प्रजार्थम् अकरोत् प्रभुः तत्र श्रद्धा मनोः पत्नी होतारं समयाचत दुहित्रर्थम् उपागम्य प्रणिपत्य पयोव्रता प्रेषितो अध्वर्युना होता ध्यायंस्तत् सुसमाहितः हविषि व्यचरत्तेन वषट्कारं गृह्णन् द्विजः होतुस्तद्व्यभिचारेण कन्येला नाम सा भवते तां विलोक्य मनुः प्राह नातिहृष्टमना गुरुं भगवन् किमिदं जातं कर्म वो ब्रह्मवादिनां विपर्ययमहो कष्टं मैवं स्यात् ब्रह्म विक्रिया यूयं मन्त्रविदो युक्ताः तपसा दग्धकिल्बिषाः कुतः सङ्कल्पवैषम्यम् अनृतं विबुधेष्विव तन्निशम्य वचस्तस्य भगवान् प्रपितामहः होतुर्व्यतिक्रमं ज्ञात्वा बभाषे रविनन्दनम् एतत्सङ्कल्पवैषम्यं होतुस्ते व्यभिचारतः तथापि साधयिष्येते सुप्रजास्त्वं स्वतेजसा एवं व्यवसितो राजन् भगवान् स महायशाः अस्तौषीधादिपुरुषं इलायाः पुंस्त्वयकाम्यया तस्मै कामवरं तुष्टो भगवान् हरिरीश्वरः दधाविलाभवत्तेन सुद्युम्नः पुरुषर्षभः स एकदा महाराज विचरन् मृगयां वने वृतः कतिपयामात्यै अश्वमारुह्य सैन्धवं प्रगृह्य रुचिरं चापं शरांश्च परमाद्भुतान् तं शितोऽनुमृगं वीरो जगामदिशमुत्तरां स कुमारो वनं मेरोगो अधस्तात् प्रविवेशः यत्रास्ते भगवान् चर्वो रममानः सगोमया तस्मिन् प्रविष्ट एवासौ सुद्युम्नः परवीरः
अपश्यत् श्रियमात्मानम् अश्वं च वडवां नृप तथा तद्धनुघा सर्वे आत्मलिङ्गविपर्ययं दृष्ट्वा विमनसो भुवन् वीक्षमाणागा परस्परं राजोवाच कथम् एवं गुणोदेशः केन वा भगवन् कृतः प्रश्नं येनं समाचक्ष्व परं कौतूहलं हिनः श्रीशुक उवाच एकधा गिरीशं द्रष्टुं ऋषयस्तत्र सुव्रताः दिशो वितिमिराभासाः कुर्वन्तः समुपागमन् तान् विलोक्याम्बिका देवी विवासा व्रीडिता वृषं भर्तुरङ्कात् समुत्थाय नीविमाश्वत पर्यधाते ऋषयोऽपि तयोर्वीक्ष्य प्रसङ्गं रममाणयोः निवृत्ता प्रययुस्तस्मान् नरनारायणाश्रमं तदिदं भगवानाग प्रियायाः प्रियकाम्यया स्थानं यः प्रविशेदे तत् स वै योषित् भवेदिति तत ऊर्ध्वं वनं तद् वै पुरुषा वर्जयन्ति सा चानुचरसंयुक्ता विचचार वनाद्वनम् अततामाश्रमाभ्यासे चरन्तीं प्रमथोत्तमां स्त्रीभिः परिवृतां वीक्ष्य चकमे भगवान् बुधः सापितं चकमे सुभ्रुः सोमराजसुतं पतिं स तस्यां जनयामास प्रोरवसमात्मजम् एवं स्त्रीत्वमनुप्राप्तः सुद्युम्नो मानवो नृपः सस्मार स्वकुलाचार्यं वसिष्ठम् इति शुश्रुम स तस्य तां दशां दृष्ट्वा कृपया वृषपीडितः सुद्युम्नस्याशयन् पुंस्त्वम् उपाधावत शङ्करम् तुष्टस्तस्मै स भगवान् ऋषये प्रियमावहन् स्वां च वाचमृतां कुर्वन्निदमाह विशाम्भते मासं पुमान् स भविता मासं स्त्री तव गोद्रजः इत्थं व्यवस्थया कामं सुद्युम्नो अवतु मेदिनीम् आचार्यानुग्रहात् कामं लब्ध्वा पुंस्त्वं व्यवस्थया पालयामास जगतीं नाभ्यनन्दन् स्म तं प्रजाः तस्योत्कलो गयो राजन् विमलश्च सुतास्त्रयः दक्षिणापदराजानो बभूवोर्धर्मवत्सलागां ततः परिणते काले प्रतिष्ठानपतिः प्रभुः प्रोरवस उत्सृज्य गां पुत्राय गतो वनम्। ॐ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां नवमस्कन्धे इलोपाख्याने प्रथमोऽध्यायः। ॐ सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। ॐ सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। ॐ श्रीमाधवाय नमः। इति श्रीमद्भागवत महापुराणं नवमस्कन्धः अथ द्वितीयोऽध्यायः। श्रीशुक उवाच एवं गतेत सुद्युम्ने मनुर्वैवस्वतः सुते पुत्रकामस्तपस्तेऽपि यमुनायां शतं समाः ततो अयजन्मनुर्देवम् आपत्न्यार्थं हरिं प्रभुम् इक्ष्वाकुपूर्वजान् पुत्रान् लेभे स्वसदृशान् दश। पृषद्रस्तु मनोः पुत्रो गोपालो गुरुना कृतः पालयामास गायत्तो रात्र्यां वीरासनव्रतः। एकदा प्राविशद्गोष्ठं शार्दूलो निशिवर्षति शयानाघाव उत्थाय भीतास्ता बभ्रमुर्व्रजे एकां जग्राह बलवान् सा चुक्रोश भयातुरा तस्यास्तत्क्रन्दितं श्रुत्वा पृषद्रोऽपि ससारः गड्गमादाय तरसा प्रलीनोड्घने निशि अजानन्नाहनद्बभ्रोः शिरः शार्दूलशङ्कया व्याघ्रोऽपि वृत्नश्रवणो निस्त्रिंशाघ्राहतस्ततः निश्चक्रामवृषं भीतो रक्तं पतिसमुत्सृजन् मन्यमानो हतं व्याघ्रं पृषद्रपरवीरः द्राक्षित्स्वहतां बभ्रुं व्युष्टायां निशि दुःखितः
तं शशापकुलाचार्यः कृताघसमघामतः नक्षत्रबन्धुशूद्रः त्वं कर्मणा भविता मुना। एवं शप्तस्तु गुरुणा प्रत्यगृह्णात् कृताञ्जलिः अधारयद्व्रतं वीर ऊर्ध्वरेता मुनिप्रियं वासुदेवे भगवती सर्वात्मनि परे अमले एकान्तित्वं गतो भक्त्या सर्वभूतसुहृत्समः विमुक्तसङ्गशान्तात्मा संयताक्षो अपरिग्रहः यदृच्छयोपपन्नेन कल्पयन् वृत्तिमात्मनः आत्मन्यात्मानमाधाय ज्ञानतृप्तः समाहितः विचचार महीं एतां जडान्ध बधिराकृतिः एवं वृत्तो वनं गत्वा दृष्ट्वा धावाग्निमुत्थितं तेनोपयुक्तकरणो ब्रह्म प्राप परं मुनिः कविः कनीयान् विषयेषु निःस्पृहो विसृज्य राज्यं सगबन्धुभिर्वनं निवेश्य चित्ते पुरुषं स्वरोचिषं विवेश कैशोरवयाः परं गतः करुषान् मानवादासन् कारुषाः क्षत्रजातयः उत्तरापतगोप्तारो ब्रह्मण्या धर्मवत्सलाः दृष्टात् धार्ष्टमभूत् क्षत्रं ब्रह्मभूयं कगतं क्षितौ नृगस्य वंशसुमतिः भूतज्योतिस्ततो वसुः वसोः प्रतीकस्तत्पुत्र ओघवानो गवत्पिता कन्या चौघवती नाम सुदर्शन उवाहतां चित्रसेनो नरेष्यन्ताद् ऋक्षस्तस्य सुतो अभवत् तस्य मीढ्वांस्ततः कूर्च इन्द्रसेनस्तु तत्सुतः वीतिहोत्रस्त्विन्द्रसेनात् तस्य सत्यश्रवाभूत् उरुश्रवाः सुतस्तस्य देवदत्तस्ततो अभवत् ततो अग्निवेश्यो भगवान् अग्निः स्वयमभूत् सुतः कानीन इति विख्यातो जातु कर्ण्यो महान् ऋषिः ततो ब्रह्मकुलं जातम् आग्निवेश्यायनं नृप नरेष्यन्तान्वयः प्रोक्तोद्दिष्टवंशमतः शृणु नाभागोद्दिष्टपुत्रोऽन्यः कर्मणा वैश्यतां गतः बलन्धनसुतस्तस्य वत्सप्रीतिर्बलन्दनात् वत्सप्रीतेः सुतः प्रांशुः तत्सुतं प्रमतिं विदुः कनित्रप्रमतेस्तस्मात् चाक्षुषोत विविंशतिसुतोरम्भः कनिनेत्रोऽस्य धार्मिकः करन्धमो महाराज तस्यासीदात्मजो नृप तस्या वीक्षित्सुतो यस्य मरुतश्चक्रवर्तयभूत् संवर्तो अयाजयदियं वै महायोग्यङ्गिरः सुतः मरुतस्य यथा यज्ञो न तथान्यस्य कश्चन सर्वं हिरण्मयं त्वासीत् यत्किञ्चिच्चास्य शोभनम् अमाध्यतीन्द्रः सोमेन दक्षिणाभिर्द्विजातयः मरुतः परिवेष्टारो विश्वे देवाः सभासदः मरुतस्य धमः पुत्रः तस्यासीद् राज्यवर्धनः सुधृतिस्तत्सुतो जज्ञे सौधृतेयो नरसुतः तत्सुतः केवलस्तस्माद् बन्धुमान् वेगवांस्ततः बन्धुस्तस्याभवन्यस्य तृणबिन्दुर्महीपतिः तं भेजालम्बुषा देवी भजनीयगुणालयं वराप्सरा यतः पुत्राः कन्या चेटविडाभवत् तस्यामुत्पादयामास विश्रवाधनदं सुतं प्राधाय विद्यां परमां ऋषिर्योगेश्वरात् पितुः विशालः शून्यबन्धुश्च धूम्रकेतुश्च तत्सुताः विशालो वंशकृद् राजा वैशालीं निर्ममीपुरीं हेमचन्द्रसुतस्तस्य धूम्राक्षस्तस्य चात्मजः तत्पुत्रात् संयमाधासीत्
कृशाश्वः सह देवजः कृशाश्वात् सोमदत्तो अभूत् यो अश्वमेधैरिडस्पतिम् इष्ट्वा पुरुषमाभाभ्यां गतिं योगेश्वराश्रितः सौमदत्तिस्तु सुमतिः तत्सुतो जनमेजयः एते वैशालभूबालाः तृणबिन्दोर्यशोधराः ॐ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां नवमस्कन्धे द्वितीयोऽध्यायः। ॐ सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।